एव। अत्र हरे कृष्ण शतपथि महोदयाः कर्मयोगिनः दशसु दिक्षु तेषां कीर्तिः शुभ्रा कीर्तिः व्यापृता वर्तते। अयं सर्वविदितविषयः एव। इदानीं तैः उत्साहः मम वर्धितः, अतः सभक्तिकसहस्राधिक नमस्कारान् निवेदयामि। अपि च अस्मिन् कार्यक्रमे वर्तन्ते प्रोफेसर् प्रमोदचन्द्रमिश्रमहोदयाः, नैकशास्त्रपारङ्गताः, मनीषी, कवयः, तेषां कवित्वम् अस्माभिः इदानीमेव श्रुतं। सर्वेषां कृते स्वरचितश्लोकैः एक स्वागतं कुर्वन्ति, अतः तेभ्यः नमस्कारान् अहं विनिवेदयामि। अस्य कार्यक्रमस्य सम्पूर्णकार्यक्रमस्य संयोजकाः भवन्ति प्रोफेसर् बुद्धेश्वर षडङ्गी महोदयाः, नैकशास्त्रपारङ्गताः, पितृतुल्याः, तेभ्यः मत्पक्षतः नमस्कारान् विनिवेदयामि। अस्य कार्यक्रमस्य सञ्चालकाः भवन्ति बहुमुख प्रज्ञाशालिनः, न केवलं काव्यशास्त्रे महाकवयः, न केवलं काव्यशास्त्रे अपि तु सङ्गणकशास्त्रे अपि अत्यन्तं निपुणाः प्रोफेसर् सोमनाथ दास् महाभागाः, तेभ्यः कृतपूर्वक नमस्कारान् विनिवेदयामि। अपि च प्रोफेसर् सत्यनारायणाचार्य महाभागाः, ते अत्र सन्ति न वेति न जाने, परन्तु तेषां मार्गदर्शने मया कार्यं कृतं। सर्वभूतहिते रताः भवन्ति पीतकाव्यशास्त्राः आचार्य सत्यनारायण महोदयाः, तेभ्यः मम हृदयपूर्वक नमस्कारान् विनिवेदयामि। एवं तदितर आचार्याः अस्मिन् कार्यक्रमे ये समवेताः सन्ति छात्राः, तेषां सर्वेषां कृते अस्य कार्यक्रमस्य पक्षतः स्वागतं विधास्यामि, एवं नमस्कारान् च विनिवेदयामि। उपलक्ष्य अलङ्कारविमर्शः कर्तुं शक्यते, काव्ये रसविमर्शः कर्तुं शक्यते, काव्ये गुणविमर्शः कर्तुं शक्यते, तर्हि दोषविमर्शः किमर्थम् इत्युक्ते वामनाचार्यः स्वकीय काव्यालङ्कारसूत्राणि इत्यस्मिन् ग्रन्थे वदति काव्यं ग्राह्यम् अर्थात् काव्यम् उपादेयं भवति। किमर्थम्? अलङ्कारात्। काव्यं ग्राह्यम् अलङ्कारात्, काव्यं ग्राह्यं भवति किमर्थम्? अलङ्कारयुक्तत्वात्। अलङ्कारः नाम अत्र उपमादयः अलङ्काराः न ग्राह्याः, परन्तु अलङ्कारः नाम सौन्दर्यं। विस्तृतार्थे अत्र अलङ्कारशब्दस्य ग्रहणम्। अलङ्कारः नाम सौन्दर्यं, सौन्दर्य अलङ्कारः। तर्हि काव्ये सौन्दर्यं कथं सम्पादनीयम्, अलङ्कारः कथं सम्पादनीयः? अर्थात् सः दोषगुणालङ्कारः आदानाभ्यां, सः नाम अलङ्कारः, तत् सौन्दर्यं दोषहानात् अर्थात् दोषत्यागात्, गुणालङ्कार आदानात् च गुणालङ्कारग्रहणात् काव्यसौन्दर्यं सम्पाद्यते। अतः तर्हि दोषाः के, गुणाः के, अलङ्काराः के, तेषां कीदृशं स्वरूपम् इत्यादिकं कुतः ज्ञेयं, तस्य ज्ञानं कस्मात् प्राप्तव्यम् इत्युक्ते शास्त्रतस्ते, ते अर्थात् दोषगुण अलङ्काराः शास्त्रतः अलङ्कारशास्त्रेभ्यः तेषां ज्ञानं प्राप्तव्यमिति वामनाचार्यः प्रतिपादयति। अपि च एते दोषाः काव्यसौन्दर्यघातकाः, काव्ये दोषसमावेशेन काव्यकलेवरम् अत्यन्तं दूषितं भवति, अतः एव निर्दोषता काव्यस्य महान् गुणः इति आचार्याः अभिप्रयन्ति। तर्हि काव्यस्य परमं प्रयोजनं किम् इत्युक्ते आनन्दानुभूतिः एव परमं प्रयोजनम्। आनन्दानुभूतिः कथं जायते? रसास्वादेन वा? रसास्वादेन आनन्दानुभूतिः जायते। तर्हि रसास्वादः केन जायते? अर्थात् अर्थावगमनेनैव रसास्वादः जायते, अर्थात् रसास्वादः अर्थनिष्ठः भवति। यदि काव्यस्य अर्थम् एव न जानीमः तर्हि रसास्वादः कथं जायते?
अर्थात आनंदानुभूति रसनिष्ठा रस अर्थनिष्ठ भवति अर्थ शब्दनिष्ठ भवति अर्थात शब्दं विना अर्थस्फूर्ति कथं जायते अतः अर्थ शब्दनिष्ठ भवति शब्द पदरूपेण भवति एवं वाक्यरूपेण अपि भवितुम् भवति अतः शब्ददोषाः पददोषाः भवन्ति पदार्थदोषाः भवन्ति वाक्यदोषाः भवन्ति वाक्यार्थदोषाः एवं रसदोषाः अलङ्कारदोषाः इत्यादयः दोषाः सम्भवन्ति यद्यपि रसः एव मुख्यः तथापि परम्परासम्बन्धेन शब्दार्थयोः ग्रहणं भवति अतः शब्दार्थदोषाः अपि दूरीकरणीयाः इति आचार्याणाम् अभिप्रायः अस्मिन् सन्दर्भे मया दोषविषये आचार्याणां कः अभिप्रायः अर्थात् काव्ये दोषाः नितरां हेयाः इति वा उत कदाचित् लघुदोषाः भवितुमर्हन्ति इति एकः विषयः प्रथमः बिन्दुः द्वितीयबिन्दुः शब्दानां कीदृशं स्वरूपं दोषाणां कीदृशं स्वरूपम् इति द्वितीयबिन्दुः तृतीयबिन्दुः दोषाणां विभागः कीदृशः इति तृतीयबिन्दुः रसदोष नाम रसदोषाः मुख्याः इत्यतः रसदोषविचारः मया अत्र कृतः इति मया स्वीकृताः बिन्दवः अत्र वर्तन्ते सर्वप्रथमं दोषविचारः अग्निपुराणे आरब्धं वर्तते अनन्तरं भरतमुनिना नाट्य हलो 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 श्रूयते हरि ओम् श्रूयते हरि ओम् श्रूयते वा श्रूयते हरि ओम् श्रूयते वा महोदय श्रूयते कथयन्तु श्रूयते खलु आम् श्रूयते श्रूयते वदन्तु अस्तु महोदय अस्तु अस्तु भरतमुनेः अभिप्रायः कः दोषविचारे इत्युक्ते ते वदन्ति अस्मिन् प्रपञ्चे गुणरहितं किञ्चित् वस्तु नास्ति तद्वदेव दोषरहितं वस्तु अपि न किञ्चिदस्ति प्रपञ्चे इति ते वदन्ति न च किञ्चित् गुणहीनं दोषैः परिवर्जितं न वा किञ्चित् तस्मात् नाट्यप्रकृतौ दोषा नात्यर्थतो ग्राह्याः अतः दोषविषये स्वकीयकाव्यालङ्कारग्रन्थे दोषविषये स्वकीयं कठोरनिर्णयम् एवं प्रतिपादयति अर्थात् काव्ये अल्पोऽपि दोषः न स्यात् इति तेषां कठोर आग्रहः वर्तते सर्वथा पदमप्येकं न निगाज्यम् अवद्यवत् विलक्षणा हि काव्येन दुःसुतेनैव निन्द्यते इति ते वदन्ति काव्ये अल्पोऽपि दोषः न स्यात् यदि कुपुत्रः जायते चेत् न केवलं तस्य निन्दा भवति लोके अपि च तस्य कुपुत्रस्य यः पिता वर्तते तस्यापि निन्दा भवति तद्वदेव काव्ये दोषः भवति चेत् अल्पोऽपि दोषः भवति चेत् सः दोषः कवेः निर्मलां शुभ्रां कीर्तिं नाशयति इति तेषाम् अभिप्रायः इतोपि वदति नाकवित्वम् अधर्माय व्याधये दण्डनाय च कुकवित्वं पुनः साक्षात् मृतिमाहुर्मनीषिणः अर्थात् काव्यरचनां न कुर्मः चेत्
कोऽपि अधर्मः नास्ति तत्र. अपि च काव्यरचनां न कुर्मः चेत् तत्र व्याधिः न भवति, रोगग्रस्ताः न भवामः. काव्यरचनां न कुर्मः चेत् दण्डः कोऽपि न लभ्यते. किन्तु कुकवित्वं पुनः साक्षात् मृतिमाहुर्मनीषिणः. कुकाव्यरचनां कुर्मः चेत्, दोषयुक्तकाव्यरचनां कुर्मः चेत् तत् साक्षात् मरणसदृशं भवति. अतः दोषयुक्त दोषाः अल्पोऽपि दोषः काव्ये न स्यात् इति कठोर आग्रहः भामहाचार्याणाम्. अनन्तरं दण्डी महोदयः, आचार्यदण्डी, तेषां ग्रन्थः काव्यादर्शः, तेषामपि कठोर आग्रहः दोषविषये वर्तते. दोषरहिता गुणालङ्कारयुक्तवाक् कामधेनुसदृशी, दोषपूर्णवाक् मूर्खज्योतिका इति ते वदन्ति. गौर्गौः कामसम्यक् प्रयुक्ता स्मर्यते बुधैः, दुष्प्रयुक्ता पुनर्गोत्वं प्रयोक्तुः सैव शंसति इति दण्डी महोदयः स्वकीय काव्यादर्शग्रन्थे प्रतिपादयति. अपि च ते वदन्ति, तदल्पमपि नोपेक्षं काव्ये दुष्टं कथञ्चन, स्याद्वपुः सुन्दरमपि चित्रेणैकेन दुर्भगं, काव्ये दोषगुणाश्चैव विज्ञातव्या विचक्षणैः, दोषा विपत्तये तत्र गुणाः सम्पत्तये यथा इति वदन्ति. अर्थात् अल्पोपदोषः काव्ये न भवितव्यः. कथमित्युक्ते, स्याद्वपुः सुन्दरमपि, शरीरम् अत्यन्तं सुन्दरं वर्तते, तथापि एकेन श्वेतकुष्ठेन सम्पूर्णशरीरं यथा नष्टं भवति, तद्वदेव अल्पेनापि दोषेण काव्यं दूषितं भवति. अतः दोषाः नितरां सुतरां हेयाः इति दण्डी महोदयः स्वाभिप्रायं प्रकटीकरोति. अनन्तरं वामनाचार्याः, तेषामपि तथैव आग्रहः, कदाचित् तथा आग्रहः नास्ति एतेषाम्. अनेन वदन्ति, प्रबन्धे मुक्तके वापि प्रसादीन् बन्धुमिच्छत यत्नः क्रोधिनः इति. परन्तु एतेषां तथा आग्रहः नास्ति, रसदोषविषये एतेषाम् आग्रहः वर्तते. अन्यत्र एकत्र वदति, अव्युत्पत्तिकृतो दोषः शक्या संव्रियते कवेः, यस्त्वशक्तिकृतो दोषः स झटित्येवावभासते. यदि कविः प्रतिभावान् भवति, तेन अव्युत्पत्तिकारणेन दोषः आचरितः चेदपि सः दोषः स्वकीयप्रतिभया आच्छादितः भवति. यदि कविः अशक्तः भवति, प्रतिभारहितः भवति चेत् तेन कृतः दोषः सुस्पष्टः प्रतीयते इति एतेषाम् अभिप्रायः. अपि च ममताचार्यः, अनन्तरं स्वकीयकाव्यलक्षणसन्दर्भे ते वदन्ति, अदोषौ शब्दार्थौ काव्यम् इति. अर्थात् दोषरहितौ शब्दार्थौ एव काव्यमिति. तथापि यत्कारोहेमेव मे यतरयः तत्रापि तापसः इति उत्तमकाव्यस्य ध्वनिकाव्यस्य यत् उदाहरणं प्रदत्तं वर्तते, तत्र अनिवृष्टविधेयांशत्वदोषः वर्तते एव. अतः एते रसभङ्गकारणभूताः ये भवन्ति ते हेयाः इति एतेषाम् अभिप्रायः. अपि च अनन्तरं साहित्यदर्पणकारः विश्वनाथ कविराजः, स्वकीय साहित्यदर्पणे प्रथमपरिच्छेदे मम्मटस्य काव्यलक्षणखण्डनसन्दर्भे वदति, अदोषौ एव शब्दार्थौ काव्यम् इति अङ्गीकुर्मः चेत् काव्यस्य प्रविरलविषयता निर्विषयता वा स्यात्. नाम अदोषौ शब्दार्थौ एव काव्यम् इति अङ्गीकुर्मः चेत् काव्यस्य लोके काव्यानि एव न सम्भवेयुः. यदि सम्भवन्ति चेदपि एकं वा द्वयं वा भवितुमर्हति. अतः प्रविरलविषयता निर्विषयता वा स्यादिति प्रतिपादयामास. अपि च
कालिदासादीनां काव्येष्वपि दोषाः तत्र प्रदर्शिताः वर्तन्ते. उदाहरणार्थं द्वयङ्गतं सम्प्रति शोचनीयतां समागम प्रार्थनया कपालिनः कला च सा कान्तिमती कलावतः त्वमस्य लोकस्य च नेत्रकोमिति इत्यत्र कला च त्वं च इति त्वं शब्द अनन्तरं चकारः योजनीयः लोकस्य च तत्र न अत्र क्रमभङ्गः जातः इत्यतः अक्रमत्वदोषः इति साहित्यदर्पणे विश्वनाथमहोदयैः तत्र प्रतिपादितः. अर्थात् कालिदासादीनां कालिदासकाव्येष्वेव दोषः भवति चेत् अदोषो शब्दार्थौ काव्यम् इति स्वीकुर्मः चेत् लोके काव्यं सम्भवति वा न सम्भवत्येव. अतः अदोषो शब्दार्थौ काव्यम् इति न ग्राह्यम्. पुनः कालिदासकाव्येषु अपाणिनीयप्रयोगाः इति शोधकार्यमपि कृतं वर्तते. अतः अदोषो शब्दार्थौ काव्यम् इति नाङ्गीकरणीयम् इति एतेषाम् अभिप्रायः. अस्मिन् सन्दर्भे कुमारिलभट्टमहोदयेन यत् प्रोक्तं तद्वचनं स्मर्यते, न चाप्यतीव कर्तव्यं दोषदृष्टिपरं मनः दोषो हविद्यमानोऽपि तच्चित्तानां प्रकाशते. सर्वदा दोषदृष्टिः मास्तु. यदि सर्वदा दोषदृष्टिं धारयामः चेत् यत्र दोषः न विद्यते तथापि दोषाः दृश्यन्ते इत्यतः सर्वदा दोषदृष्टिः मास्तु इति कुमारिलभट्टेन प्रोक्तमस्ति. तर्हि इदानीं दोषस्वरूपविचारं कुर्मः. दोषस्वरूपं सर्वप्रथमम् अग्निपुराणे प्रोक्तमस्ति. तत्र उद्वेगजनको दोषः, दोषः नाम उद्वेगजनकः इति अग्निपुराणे प्रोक्तमस्ति. पुनः भरतमुनिः, भरतमुनिना स्वकीय नाट्ये परन्तु गुणयाः एव वर्यस्ता गुणाः काव्येषु कीर्तिताः. भाषा कापि न दत्ता भामः यः अभिप्रायः गुणविपर्यस्ताः दोषाः इति स एव अभिप्रायः दण्डीमहोदयः. दण्डीमहोदयेन दण्डीमहोदयविपर्याः दोषाः इत्येव. पुनः वामनाचार्याणामपि गुणविपर्यात्मानो दोषाः इति वामनाचार्येणापि एवमेव प्रतिपादितं वर्तते. अर्थात् भरतमुनेः नाम अग्निपुराणं विहाय भरतमुनेः आरभ्य वामनाचार्यपर्यन्तं गुणविपर्यात्मानो दोषाः इत्येव स्वरूपं प्रतिपादितमस्ति. अनन्तरम् आनन्दवर्धनाचार्य आरभ्य विश्वनाथपर्यन्तं दोषस्य स्पष्टस्वरूपं प्रतिपादितं वर्तते. आनन्दवर्धनाचार्यः वदति, अनौचित्याद्रिते नान्यत् रसभङ्गस्य कारणं प्रसिद्धौचित्यबन्धस्तु रसस्योपनिषत्परा इति. नाम अनौचित्यमेव रसभङ्गस्य कारणं भवति इति. नाम रसभङ्गकारणभूताः ये भवन्ति ते एव दोषाः. रसभङ्गस्य कारणं किम् इत्युक्ते अनौचित्यमेव आचार्याणाम् अभिप्रायः. अनन्तरं मम्मटाचार्यः मुख्यार्थहतिः दोषः, मुख्यार्थस्य हतिः यैः जायते येन जायते स एव दोषः. रसस्य मुख्यः मुख्यार्थः मुख्यः कः? रसः. रसस्य मुख्यः तदाश्रयाद् वाच्यः इति मम्मटाचार्याणाम् अभिप्रायः. पुनः विश्वनाथाचार्येण रसापकर्षकाः दोषाः इति प्रतिपादितम्. रस अपकर्षकाः ये भवन्ति ते एव दोषाः इति आनन्दवर्धनाचार्याणां एवं मम्मटाचार्यं विश्वनाथाचार्याणामपि मतम् एकमेव इति अभिप्रायमेकमेव इति ग्रहीतुं शक्नुमः. अनन्तरम् इदानीं दोषविभागं द्रक्ष्यामः. भरतमुनिना दशदोषाः प्रोक्ताः. एवं तत्र विभागः न कृतः, परन्तु दशदोषाः प्रोक्ताः सन्ति. अगूढमर्थान्तरमर्थहीनं भिन्नार्थमेकार्थम् अभिप्लुतार्थं न्यायादपेतं विषमं विसन्धि शब्दच्युतं वै दश काव्यदोषाः इति दशदोषान् प्रतिपादयामास. अनन्तरं
अनन्तरं भामहः स्वकीय काव्यालङ्कारे चतुर्षु स्थलेषु दोषविचारम् अकरोत्, विस्तृतविचारं कृतवन्तः भामहाचार्याः. परन्तु दोषस्य किं स्वरूपं, दोषस्य परिभाषा न दत्ता, अपि च दोषविभागम् अपि न कृतवन्तः. अपि च अत्र दोषाः विकीर्णाः वर्तन्ते, क्रमशः तेषां स्वरूपं ते न प्रतिपादितम्, एवं विषयाः तत्र तत्र विकीर्णाः वर्तन्ते. तत्र दोष प्रथमपरिच्छेदे रीतिविचारं कृत्वा षड् दोषान् एवं विवृणोति. स्नेयार्थक्लिष्टमन्यार्थम् अवाचकम् अयुक्तिमत् गूढशब्दाभिधानं च कवयो न प्रयुज्यते इति. पुनः अस्मिन्नेव स्थले पुनः चतुर्णां दोषाणां विवरणं ददाति, श्रुतिदुष्ट, अर्थदुष्ट, कल्पनादुष्ट, श्रुतिकष्टम् इति. पुनः द्वितीयपरिच्छेदे सप्त उपमादोषान् प्रतिपादयामास. एते उपमादोषाः पूर्वं मेधावि आचार्य मेधाविमहोदयेन प्रोक्ताः इति ते स्वयं प्रकटीकुर्वन्ति. हीनता सम्भवो लिङ्गवचोभेदो विपर्ययः उपमानाधिकत्वञ्च तेनासदृशतापि च तयेत उपमादोषाः सप्त मेधाविनोदिताः इति. आचार्य मेधावी इति कोऽपि आलङ्कारिकः आसीत् इति नाम भामहाचार्यः स्थलद्वये तेषां नामग्रहणं कुर्वन्ति. पुनः रुद्रकाचार्यः अपि मेधावीमहोदयस्य नामग्रहणम् अकरोत्. अनेन ज्ञायते रुद्रकाचार्यः आलङ्कारिकः आसीत् इति. परन्तु तेषां कोऽपि ग्रन्थः नोपलभ्यते इदानीम्. एवं चतुर्थपञ्चमपरिच्छेदयोः काव्यदोषाणां विस्तृतविचारः कृतः वर्तते भामहाचार्येण. परन्तु दोषस्वरूपं न प्रतिपादितम्, अपि च दोषाः तत्र तत्र विकीर्णाः वर्तन्ते, क्रमशः न प्रतिपादिताः इति कश्चन लोपः एव भामहाचार्याण. एवम् अष्टादशदोषाः प्रोक्ताः सन्ति, बहुविधविचारः वर्तते तत्र. प्रायः सप्तत्यधिक एकशतकारिकासु दोषाणां विशदविचारः अत्र दृश्यते भामहाचार्यस्य काव्यालङ्कारग्रन्थे. आचार्यदण्डिमहोदयः भामः प्रतिपादित प्रतिज्ञा हेतु दृष्टान्तहीनदोषाणां खण्डनं करोति एते महोदयः. दण्डी प्रोक्ताः प्रायः सर्वे दोषाः भरतमुनिप्रतिपादित दशदोषान् आधारीकृत्यैव सन्ति. केवलम् अपक्रमदोषः एव भरतमुनेः प्रभावः नास्ति, तदित अतिरिक्तदोषेषु सर्वेषां नाम भरतमुनेः प्रभावः दरीदृश्यते. दोषवर्णनसन्दर्भे भामहस्यापि प्रभावः दृश्यते. अतः वदति यथाशक्ति दोषरहितकाव्यरचना करणीया, किन्तु प्रतिभायुक्तकवेः काव्येषु दोषाः अपि दोषसीमाम् अतिक्रमन्ति इति दण्डिमहोदयैः प्रोक्तमस्ति. अनन्तरं वामनाचार्यः सर्वप्रथमं वामनाचार्येणैव दोषविभागः कृतः वर्तते. वामनाचार्येण रचितः ग्रन्थः काव्यालङ्कारसूत्राणि इति. तत्र द्वितीयाधिकरणे अध्यायद्वये दोषविवेचनं कृतं वर्तते. तेषां मते अपि गुणविपर्याः एव दोषाः भवन्ति. वामनाचार्यस्य दोषनिरूपणे भरतभामः दण्डिनां प्रभावः वर्तते एव. गुणानामिव दोषाणामपि भेदद्वयम् आचार्यैः प्रतिपादितम्, शब्दगतदोषाः, अर्थगतदोषाः, एवं पञ्चपददोषाः प्रतिपादिताः, पञ्चपदार्थदोषाः, एवं त्रयः वाक्यदोषाः, सप्तवाक्यार्थदोषाः इति आहत्य विंशतिदोषान् अयम् अङ्गीकरोति. दोषविवेचनस्य अन्ते वामनाचार्यः वाक्यवाक्यार्थदोषाः सर्वथा त्याज्याः, किन्तु शब्ददोषाः अर्थदोषाः सूक्ष्मत्वात् स्थानविशेषेण गुणवत्वमपि प्राप्नुवन्ति इति वदति. एते वाक्यवाक्यार्थदोषास्त्यागाय ज्ञातव्याः इति. पुनः आनन्दवर्धनाचार्याः रसदोषान् प्रतिपादयति. विरोधिरससम्बन्धिविभावादिपरिग्रहः
विस्तरेण आन्वितस्यापि वस्तुनोन्यस्य वर्णनम् अकाण्डैव विचित्रकाण्डे च प्रकाशनम् परिपोषं गतस्यापि भुवनपुण्येन दीपनम् रसस्य स्याद् विनोदाय वृत्यनौचित्यमेव च इति रसदोषान् प्रतिपादयति आनन्दवर्धनाचार्यः. पुनः मम्मटाचार्यः पददोषान् पदार्थदोषान् पदार्थवाक्यार्थ रसदोषान् प्रतिपादयामः. पुनः विश्वनाथः अपि ते पुनः पञ्चधामताः ते पञ्चधा भवन्ति इति स्पष्टरूपेण दोषविभागं कृतवन्तः. पदे तदंशे वाक्यार्थे सम्भवन्ति रसेऽपि यत् इति अर्थात् मम्मटाचार्यः एवं विश्वनाथः अपि पददोषाः पदार्थदोषाः वाक्यदोषाः वाक्यार्थदोषाः रसदोषाः इति पञ्चधा दोषविभाजनं कृतवन्तः. नाम काव्यदोषोभ्यः पृथक् अलङ्कारदोषाणाम् असम्भवं प्रतिपादयति. इत्युक्ते केचन आचार्याः भामहाचार्याः उग्मदोषान् प्रतिपादयामास. एवं भोजराजः पुनः अप्पय्यदीक्षितः इत्यादयः उपमा दोषान् प्रतिपादयामासुः. परन्तु मम्मटाचार्येण उपमादोषाः न प्रतिपादिताः. विश्वनाथः वदति एते उपमादोषाः ये सन्ति तद् अतिरिक्तदोषेष्वेव अन्तर्भवन्ति ते पृथक् न ग्राह्याः इति विश्वनाथस्य अभिप्रायः. अन्ततो गत्वा मम्मटाचार्यः एवं विश्वनाथः अपि दोषाणां गुणत्वप्रतिपादनम् इत्युक्ते केचन नित्यदोषाः भवन्ति केचन अनित्यदोषाः भवन्ति. श्रुतिदुष्टादयः दोषाः अनित्यदोषाः अर्थात् इति श्रुतिदुष्टत्वम् इति एकः दोषः वर्तते. श्रुतिदुष्टत्वं केवलं अथवा नायिकायाः समीपं गत्वा चञ्चद्भुज एवं वदति चेत् सा भीत्या पलायनं करोति. अतः तादृशेषु स्थलेषु श्रृङ्गारादि रसेषु श्रुतिदुष्टत्वं दोषः. अतः रौद्रादिरसे यदि सहासः वीरः अत्यन्तो कुपितः इति वदति चेत् कोऽपि दोषः नास्ति. अपि च तत् गुणः एव भवति. अतः श्रुतिदुष्टादयः केचन दोषाः अनित्यदोषाः भवन्ति केचन नित्यदोषाः भवन्ति. व्याकरणदोषः भवति चेत् सः नित्यदोषः सर्वदा ते त्याज्याः एव भवन्ति कदापि ते गुणत्वं न प्राप्नुवन्ति. अतः एवं रूपेण नित्यदोषाः केचन अनित्यदोषाः केचन इति विभागः कृतः दृश्यते. इदानीं नाम पददोषाः सन्ति पदार्थदोषाः सन्ति वाक्यदोषाः वाक्यार्थदोषाः रसदोषाः उपमादोषाः नाम विषयस्य विपुलता वर्तते. अतः मया के दोषाः ग्राह्याः सर्वे सर्वान् प्रतिपादयितुं तु न शक्यते यतोहि समयाभावः अपि च विपुलत्वं वर्तते. इत्यतः एवं कुर्वन्तु कामाख्यामा केवलं नामतः दोषान् उपस्थाप्य ते परं दोषद्वयं दोषत्रयं वा सोदाहरणं कृतवती महोदय. अस्तु अस्तु. तत्र साहित्यदर्पणे विश्वनाथमहोदयैः ये रसदोषाः नाम रसः मुख्यः इति प्रायः सर्वैः अङ्गीक्रियते अनन्तराचार्यैः. अतः रसदोषाः एव मुख्याः इति मत्वा रसदोषान् अहं स्वीकृतवती. साहित्यदर्पणे एवं प्रतिपादितं वर्तते रसस्योक्तिः स्वशब्देन स्थायि सञ्चारिणोरपि परिपन्थिरसाङ्गस्य विभावादेः परिग्रहः आक्षेपः कल्पितकृच्च दनुभावविभावयोः अकाण्डे प्रथमच्छेदौ तथा दीप्तिः पुनः पुनः अङ्गिनो अननुसन्धानम् अनङ्गस्य च कीर्तनम् अतिविस्तृतिरङ्गस्य प्रकृतीनां विपर्ययः अर्थानौचित्यमन्यच्च दोषा रसगतामताः इति रसदोषाः प्रतिपादिताः. रस विरणं किञ्चित् द्रक्ष्यामः. रसस्योक्तिः स्वशब्देन इत्युक्ते रसास्वादः कथं विभावानुभावे विचारि संयोगात् रसनिष्पत्तिः इति वयं जानीमः. अर्थात् एकस्मिन् स्थले एकः रसः वर्तते चेत् तस्य रससम्बन्धिनः विभाव रससम्बन्धिनां
विभावादीनां वर्णनैव वर्णनेनैव तत्स्फूर्तिः जायते तर्हि अत्र शृङ्गारवसः इति शब्देन न वाच्यः यदि शब्देन उच्यते चेत् सः दोषः भवति रसभङ्गहेतुः भवति उदाहरणार्थम् अहं शुनकस्य चित्रलेखनं करोमि तत्र अयं शुनकः इति अधः लिखामि चेत् लेखनस्य आवश्यकता न भवति यदि आवश्यकता भवति तर्हि तच्चित्रं मया सम्यक् निर्मितम् इत्यर्थः तद्वदेव तत्र विभावादीनां वर्णनैव रसस्फूर्तिः स्वयं जायते अत्र अयं रसः इति रसशब्दः स्वशब्देन न वाच्यः इति वदति रसस्योक्तिः स्वशब्देन उदाहरणार्थं तामुद्वीक्ष्य पुरङ्गाक्षीं रसो नः कोऽप्यजायत पुरङ्गाक्षीं ताम् उद्वीक्ष्य दृष्ट्वा नः अस्माकं रसः कोऽपि अजायत अत्र पश्यन्तु रसः रसः अजायत रसशब्द रसशब्दः स्वशब्देन कथितः अतः अयं रसभङ्गहेतुः भवति पुनः चन्द्रमण्डलमालोक्य शृङ्गारे मग्नमन्तरं चन्द्रमण्डलम् आलोक्य मनः शृङ्गारे मग्नम् इति शृङ्गारः इति स्वशब्दवाच्यः रसशब्दः स्वशब्देन उक्तः वर्तते अयं रसभङ्गहेतुः स्थायिभावस्य स्वशब्दवाच्यत्वं नाम स्थायिभावानामपि स्वशब्दग्रहणं न करणीयं सोऽपि रसभङ्गहेतुः भवति अजायतरसिस्तस्य त्वयि लोचनगोचरे त्वयि लोचनगोचरे रतिः अजायत रतिः शृङ्गाररसस्य स्थायिभावः अत्र स्थायिभावस्य स्वशब्दकथनम् अतः दोषः पुनः व्यभिचारिणः स्वशब्दवाच्यत्वम् जाता लज्जावती मुग्धा प्रियस्य परिचुम्बने कामाख्या मां न श्रूयते भो इति कथनेन सा लज्जावती जाता इति अभ्यन्तरेण तत्तु मृतः अर्थः दृश्यते एव अतः अयं इत्थं परिष्कर्तुं शक्यते इति प्रतिपादितं वर्तते अनन्तरं द्वितीयः दोषः परिपन्थिरसस्य विभावर्णनं परिपन्थिः नाम विरोधिरसस्य विभावादि वर्णनं मानम् आकुरु तन्व्यङ्गि ज्ञात्वा यौवनमस्थिरम् तस्याः समीपं गत्वा नायकः वदति हे तन्व्यङ्गि यौवनम् अस्थिरं वर्तते अतः मानं मा कुरु अभिमानं मा कुरु नाम यौवनम् अस्थिरं वर्तते इति सा तत्र सन्दर्भः शृङ्गाररससम्बद्ध शृङ्गाररससम्बद्धः वर्तते एतत् यौवनम् अयं प्रपञ्चः अनित्यः क्षणिकः यौवनम् अस्थिरम् इत्यादि वेदान्तप्रतिपादकं वाक्यानि नाम शान्तरसप्रतिपादकविभावादीनां वर्णनम् अत्र वर्तते नाम शान्तरसः शृङ्गाररसस्य विरोधिरसः तस्य विभावादिवर्णनम् अत्र दृश्यते इत्यतः अत्र विरोधिरसविभावादिवर्णवत् दोषः वर्तते पुनः तृतीयः दोषः आक्षेप्यः कल्पितः कृच्छ्रात् अनुभावविभावः अतः विभावादीनां कष्टकल्पना तत् यत्र विभावादयः स्पष्टाः न भवन्ति सोऽपि रसभङ्गहेतुः भवति अनन्तरं चतुर्थः दोषः अकाण्डे प्रथनम् अकाण्डे इत्युक्ते अनवसरे प्रथनं विस्तारः नाम अनवसरसन्दर्भे अपि विस्तृतवर्ण तस्य विस्तृतवर्णनम् उदाहरणार्थं वेणीसंहारे द्वितीयाङ्के प्रवर्तमान अनेकवीरसंशये काले दुर्योधनस्य भानुमत्या सह शृङ्गारप्रथनं तत्र युद्धकालः सर्वे युद्धाय सन्नद्धाः सन्ति तत्र दुर्योधनः भानुमत्या सह शृङ्गारं कर्तुं गच्छति अतः तत्र अकाण्डे प्रथनम् अकाण्डे अनवसरे तत्र विस्तारवर्णनं कृतमस्ति सः दोषः अकाण्डे भङ्गः अकाण्डे छेदः अनवसरे तस्य छेदः भवति चेत् सोऽपि रसभङ्गहेतुः यथा महावीरचरिते
रामपरशुरामरयोः परस्पर कोपस्य उत्कर्ष प्राप्ते सति कङ्कणमोचनाय गच्छामि इति रामस्य उक्तिः. तत्र रामपरशुरामयोः मध्ये परस्पर वाग्युद्धं प्रचलति. कोपः तारास्थायां वर्तते. तदानीं श्रीरामः वदति अहं कङ्कणमोचनाय गच्छामि इति. तत्र अकाण्डे भङ्गः रसभङ्गो जातः. पुनः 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 रसस्य दीप्तिः कुमारसम्भवमहाकाव्ये प्रतिविलापः. तत्र कामदैवस्य भस्मीकरणानन्तरं तं कामदेवं भर्तारं दृष्ट्वा सा रतिदेवी अत्यन्तं विलपति विलपति तेषां विलापसम्बद्धविभावादीनां वर्णनं करोति. रसस्फूर्तिः जायते. पुनः तदेव वर्णनं पुनः पुनः करोति चेत् तत्र रसभङ्गकारणं भवति. तथा तथा कालिदासेन कृतं वर्तते इत्यतः पुनः पुनः रसस्य दीप्तिः अयं दोषः. अङ्गिनो अननुसन्धानम् इत्युक्ते प्रधानपात्रस्य विस्मरणं. रत्नावल्यां चतुर्थे अङ्के कांसुकिनः बाभ्रव्यस्य आगमने सागरिकायाः विस्मृतिः. कांसुकी बाभ्रव्यः आगच्छति, सागरिकां विस्मरति. तयोः वार्तालापः एवं विस्तृतवर्णनं सागरिकां विहाय. सा तु प्रधान पात्रं वर्तते अस्य अस्मिन् नाटके. तां विहाय बाभ्रव्येण सह विस्तृत वार्तालापः एवं वर्णितः वर्तते. अतः अङ्गिनः अननुसन्धानम् इत्यस्य. अनङ्गस्य च कीर्तनम्. अनङ्गः अप्रधानः यः वर्तते, अप्रधानविशेष्य बहुधा कीर्तनं. कर्पूरमञ्जरी नामक सट्टके राज नायिकयोः स्वयं कृतं वसन्तस्य वर्णनम् अनादृत्य वन्दिवर्णितस्य प्रशंसनं. नाम नायकेन वसन्तवर्णनं कृतं, पुनः नायिकया कृतम्. एतयोः कृतवसन्तवर्णनस्य प्रशंसाम् अकृत्वा वन्द्यवर्णितस्य वसन्त ऋतुवर्णन प्रशंसनं करोति कविः. अतः अनङ्गस्य च कीर्तनं. सः तथा अप्रधानः अप्रधानपात्रस्य बहुधा वर्णनं वर्तते. सोऽपि रसभङ्गकारणम्. अङ्गस्य अतिविस्तृतिः अप्रधानस्य अतिविस्तृत वर्णनम् अपि. किरातार्जुनीये किराते अर्थात् किरातार्जुनीये नामैकदेशे नामग्रहणम्. अर्जुन तपोभङ्गार्थम् आगतानाम् अप्सरसां जलक्रीडादि विलासवर्णनम् इत्युक्ते तत्र अर्जुनः तपसि निमग्नः भवति. तदानीं तपोभङ्गं कर्तुम् अप्सराः तत्र आयान्ति. तेषां विलासवर्णनं बहु विस्तृतरूपेण कृतं वर्तते. अतः सोऽपि दोषः एव. प्रकृतिविपर्ययम् इत्युक्ते धीरोदात्तस्य रामस्य धीरोद्धतवच्छद्मनावालिवधः. इदानीं रामायणेपि सः प्रसङ्गः वर्तते. छद्मनावालिवधं करोति श्रीरामः. परन्तु काव्येषु तादृश प्रसङ्गाः त्यक्तव्याः इति भावार्थः. तद्वदेव देशकालादीनाम् अन्यथा वर्णनम्. उदाहरणार्थम् एप्रिल् मासे चेन्नैनगरस्थाः जनाः चेन्नैनगरं दन्तवीणां वादयति इति वदामः चेत् तत् देशविरुद्धं कालविरुद्धम्. इत्युक्ते एप्रिल् मासे महानाटकः भवति. दन्तवीणां वादयन्ति इत्युक्ते तत्र शैत्येन एवं कुर्वन्ति इत्यर्थः. शैत्येन बाधाम् अनुभवन्ति इत्यर्थः. अतः तत्र देशविरुद्धं कालविरुद्धं प्रकृतिविरुद्धं यद्वर्तते एते सर्वेपि रसदोषानाचार्येणापि रसदोषान् प्रतिपादिता रसदोषाः प्रतिपादिताः. एवं ममटाचार्येणापि रसदोषाः प्रतिपादिताः. परन्तु मया केवलं साहित्यदर्पणे ये रसदोषाः सन्ति तान् किञ्चित् यथाशक्ति मम शक्तिम् अनतिक्रम्य किञ्चित् प्रतिपादितं मया. अत्र नाम साहित्यशास्त्रपारङ्गताः वर्तन्ते. तान् स्मृत्वैव किञ्चित् गाण्डीवंशंसते हस्तात् इतिवत् भीतिः जायते मनसि. अतः विषयदोषाः भाषादोषाः अवश्यं भवन्त्येव. अतः मदीयदोषाः क्षन्तव्याः. अहं क्षमां याचे. ये गुणाः सन्ति ते अत्र गुणग्राहिणः वर्तन्ते. गुणान् गृह्णन्तु इति पुनरेकवारं सम्प्रार्थ्य पुनरेकवारम् अमुम् अवकाशं दत्तवद्भ्यः सर्वेभ्यः धन्यवादान् वितीर्य विरमामि. धन्यवादः. अस्तु, सुमनाथ अस्ति वा? बहु शोभनं
कामाख्याम् महोदया एव वस्तुतः काव्यप्रकाशे दीर्घतमेषु अध्यायेषु दोषाध्यायस्य पञ्चदोषाः सन्ति पददोषाः पदांशदोषाः अर्थदोषाः वाक्यदोषाः पुनश्च रसदोषाः अन्तिमे रसदोषाः एव परिचालोचिता वस्तुतः वाक्यप्रकाशात्मकं काव्यम् अथवा रसध्वनिमुदरीकृत्य एव काव्यसंसारः प्रचलति एतदर्थं रसदोषानां ज्ञानं नितराम् अपेक्ष्यते किन्तु ये छात्राः सन्ति अवश्यमेव ते पददोषं प्रति यत्नशीलाः भवेयुः किमर्थमिति कृते तत्र पददोषं न ज्ञात्वा रसदोषं प्रति प्रायशः गन्तुं न शक्यते किमर्थमिति कृते आदौ तु वाच्यार्थस्य बोधः अपेक्ष्यते वाच्यार्थबोधकाले पददोषानाम् एव आग्रह झटिति भवति एतदर्थं तत्र पददोषाः पदांशदोषाः वाक्यदोषाः अपि ज्ञातव्याः तत्तु तथापि बहु शोभनं वयं कृतकृत्याः नास्त्यत्र सन्देहस्य अवसरः अस्तु इदानीं तु धन्यवादस्य कालः समागतः अहम् अनुरुन्धे अस्माकं मध्ये गुरुमहोदयाः सन्ति वा कल्याचक् आदर्श संस्कृत महाविद्यालयस्य न सन्ति अस्माभिः सह सन्ति आचार्याः हरिकृष्ण पट्टजोषि महोदयाः एतावत् बेल्लूर् इत्यस्य इति स्थानस्य रामकृष्णविद्यामन्दिरे वरिष्ठाः शाब्दिकाः न केवलं शाब्दिकाः अपि तु काव्यशास्त्रे तलस्पर्शिनः विद्वांसः अहम् अनुरुन्धे आचार्या इदानीं सर्वेभ्यः धन्यवादवाक्यम् अर्पयिष्यन्ति आचार्यः हरिकृष्णपट्टजोषि महोदय नमो नमः नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः महान् अयं प्रमोदस्य विषयः यत् अस्मिन्नेव रमणीयकाले तत्र साहित्यशास्त्रम् उदीकृत्य विशेषतः दोषमेव आसीत् महान् अत्र विचारः संस्थापितः तत्र अस्माकं ये मुख्याः सन्ति अध्यक्षाः हरिकृष्णशतपथिमहोदयाः तेषामेव वचो विन्यासैः वयम् अतीव उपकृताः ते तेषां सकाशात् एव इदं वचनामृतं श्रोतुं वयम् एव अर्हाः अतः तेभ्यः सादरं प्रणतिततिः निवेद्यते अनन्तरं ये अत्र प्रमोदचन्द्रमिश्रमहोदयः अस्माकं गुरुपादाः सन्ति स्वागतवाक्यं व्याहरन्तः ते तु महाकवयः आशुकवयश्च झटित्येव श्लोकानेव विरचद्य सर्वेषाम् अतिथिनां स्वागतं कर्तुमेव समर्थाः सन्ति न केवलं श्लोकरचने तेषामपि वचनविन्यासः ललितललितः भवति अतैव तेषामेव महोदयानां चरणकमलयोः प्रणामः निवेद्यते पुनरपि अत्र ये अस्माकं सहृदयाः सन्ति अस्माकं सर्वेषां प्रोत्साहकाः तत्र राधामाधवदासमहोदयाः रघुनाथपण्डामहोदयाः सन्ति ते अत्र अस्मान् प्रोत्साहयन्ति संस्कृतस्य कार्यक्रमम् अग्रे स्थारयितुं ये सर्वदा बद्धपरिकराः सन्ति तेभ्यः नमो वाकं प्रशास्महे पुनरपि भारतस्य अत्र उपस्थिताः सर्वे लब्धप्रतिष्ठाः विद्वांसः तस्मिन् तस्मिन् शास्त्रे कृतभूरि परिश्रमाः तलस्पर्शिनः एव सङ्ख्यावन्तः तेभ्यः सर्वेभ्यः एव व्यासस्य परिवारपक्षतः तत्तु प्रणामाञ्जलिः निवेद्यते पुनरपि अत्र विशेषः अस्ति मुख्यवक्त्री या कामाख्याम्बा विद्यते तासामिव मुखारविन्दात् वयं साहित्यस्य रसदोषविषयम् एव श्रुत्वा कृतकृत्याः धन्यधन्यः तासामेव वचनं समेषाम् उपकाराय स्यात् अत एव ताभ्यः अपि कार्तज्ञवचः विनिवेद्यते अन्येपि ये अत्र उपस्थिताः सन्ति छात्राः अन्ये अध्यापकाः विद्वांसः गवेषकाः कवयः ये ये अत्र तत्तत् शास्त्रे एव कृतभूरिपरिश्रमाः विद्वांसः सन्ति तेभ्यः सर्वेभ्यः एव
तत्र अस्माकं व्यासश्री परिवार पक्षतः तत्र धन्यवादादिकं विदर्ज्य विरम्यते विस्तरात् नमो नमः। बहु धन्यवादः आचार्यः पट्टजोशी महोदयः, भवतां कृते अपि धन्यवाद वाक्यं व्याह्रियते। अस्तु, इदानीं शान्तिपाठस्य कालः समागतः। अच्छा, आगामिनि भानुवासरे वयं श्रोष्यामः अस्माकं प्रियतमः भ्रातरः भवति देवाशिष पाणिग्राही महोदय। देवाशिष पाणिग्राही महोदयः तु श्रीजगन्नाथसंस्कृतविश्वविद्यालये साहित्यविभागीयाः अध्यापकाः सन्ति। तेषां मुखारविन्दात् वयं तावत् श्रोष्यामः काव्यगुणाः, काव्यगुणमुररीकृत्य आगामिनि सप्ताहे कार्यक्रमो भविष्यति। इदानीम् अहम् अनुनन्दे अस्माकं महर्षिव्यासदेव राष्ट्रियपाठ्यविद्या गवेषणाकेन्द्रस्य ते निर्देशकाः सन्ति आचार्य उमाकान्तपण्डामहोदयाः। तेषां मुखारविन्दात् वैदिकीं भारतीम् एव आगमिष्यति, सा तु अस्माकं कृते शान्तिदायिका स्यात्। आदित्य वर्णम तमसा पुरस्तात् तुमेक विदित्वा मृत्युमांगमेति नान्या पंथावि जतेयायनाय। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पुनस्य पुनमादाय पुनमेवावशिष्यते। ओम तहो शांति अंतरिक्षम शांति पृथ्वी शांति राप शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्मा शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति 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 ओम।